కళ్యాణోత్సవం కానీ పేర్లు నమోదు చేయించుకున్నటువంటి గృహస్థులు మరియు ప్రత్యక్ష మాధ్యమంలో వీక్షిస్తున్నటువంటి గృహస్థులు వారి వారి ఇష్టదైవాన్ని మనసులో స్మరించుకుంటూ ఇప్పుడు చెప్పేటటువంటి సంకల్పాన్ని తిరిగి చెప్పవలసిందిగా కోరుతున్నాం. శ్రేయఃకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే అస్మిన్ శ్రీనివాసస్వామినః కళ్యాణోత్సవం కర్మాంగం మమ. గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేరు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికల్ని, ప్రార్థనని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం సహ పరివారాణాం సహ బాంధవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్యాణాం అభివృద్ధ్యర్థం ఉత్తరోత్తర కైంకర్యాణాం అభివృద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామి కరుణ కటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణోత్సవం ఆచార్యముఖేన అహం కారయిష్యే. సర్వం శ్రీనివాసార్పణమస్తు. హరి ఓం. ఓం నమః సరస్వతే నమః సఖీనాం పురాణాం చక్షుషే నమో దివై నమః పృథివ్యై సప్రభామే గోపాయ ఏ సభ్యాః సభాసదః తానంత్ర్యావదః కురు సర్వమాయురపాసదాం. సర్వేభ్యः శ్రీ వైష్ణవేభ్యో నమః. ఇదం బ్రహ్మ పుణీమహే బ్రహ్మా పునాతు శుక్లాం వరధరం విష్ణుం శివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతే. యస్య ద్రదవక్త్రాద్యాః పార్షద్యాః పరశ్వతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనందమాశ్రీ. శ్రోతస్మార్తాదికం కర్మనిఖిలం యనసూత్రితం తస్మై సమస్త వేదార్థ విదే విఘనసే నమః. హృదయస్మృతినిధి పూర్ణం శాస్త్రకల్లోలసంకులం విష్ణుభక్తితకం శుద్ధం వందే శ్రీవిఘ్నోర్ణవం. ప్రాణానాయమ్యాం. ఓం భూః ఓం భువః ఓం స్వః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం
ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ज्योतिरसामृतं ब्रह्म भूर्भुवस्सुराम् अस्यां शुभदवस्य देवस्य भगवतो नारायणस्य श्रीहपदेवोत्तमस्य श्रीभूनीलासमेतस्य श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिल परिधिपरिस्नाथ सर्ववृत्तन्त्रवशुद्धत्तं शान्तत्थं सगपुण्यावाचकर्म करिष्यन्नादो निर्विघ्नसमाप्यर्थं विश्वक्सेनाराधनं तदङ्गपूर्वे करकाराधनं करिष्ये ओं धारासप्तशमांशेषु सरस्वरस्वरिभूर्देषु अभोभिरण्ठन् प्रतिपादिष्ये गृह्णं तां त्रिगं शर्मा इदमापश्वा शुद्धमा शान्ता शान्तमा श्वा शुद्धमा पूता पूतमा पुण्याः पुण्यतमा मेध्या मेध्यतमा मतां त्रसाः पूता ब्रह्मपवित्रेण पुता सूर्यसरस्वती आपो वायुं सर्वं विश्वाभूतान्यापः प्राणावापः पशवापो नमापों दापः सम्राडापो विराडापः स्वराडापः छन्दागुष्यापो ज्योतिगुष्यापो यजुगुष्यापः सत्यमापः सर्वा देवतापो भूर्भुवस्वरापोम् अस्मिन् कुम्भेऽङ्गाचरित्रावाहयामि यदेशतं वृणे सहस्रं विज्ञाः पाशाविदाः पुरुत्रा तेभ्योऽनन्द्रस्वताद् विष्णुरुष्वे देवा मुञ्चन्तमतस्सस्या वरुणमावाहयामि प्रेयसमावाहयामि रक्ताम्बरधरमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः वरुणस्येदमासनं वरुणाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनीयं समर्पयामि यते प्लतस्त्रोत्र्याभरणम् उपवीतपुष्पगन्धधूपदीपालङ्कारार्थाः इमे क्षुधा सर्वोपचाराः सर्वतीर्थलं पुण्यं पावनं सर्वकारणं विष्णुपादोद्भवं शुद्धं सर्वमङ्गलदायिना करिष्यमाण सकर्मणान् निर्विघ्नसमाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं च दुर्बाहुं शङ्खचक्रसंयुतं ज्याप्तिं सङ्केतं पुष्पर्धवाहनं पूर्वाषाढोद्भवं देवं दक्षिणाकुमर्चेत् आग्नेयस्माद्दिदामहेत्वाश्वेदात्तं एतत्सम्भवः वैराजन्ते स्वतन्निधत्तां वृक्षां ऋषभुरानाम्नादि यामे सान्दन्दान् धातु ओं भूः पद्माकर्णले विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अभिधमावाहयामि तत्तत्नीं सूत्रवतीमावाहयामि वामे ज्यामावाहयामि तत्तत्निकस्सेनस्येदमासनं विश्वक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाद्यं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि विश्वक्सेन स्मृत राजा भगवान् सर्वकर्मणा तस्मान्यनुभासेत कर्मणान् विघ्नशान्ति आरम्भे कर्मणान् पुष्टे विज्ञानान् परसमाप्य च कुर्यात् सर्ववारस्य विश्वक्सेनस्य पूजनं भगवद्ब्रह्मनाथः पुण्यः पुण्याहं वाचयिष्ये ओं वाच्यतां सुपुण्याहं करोमि कुरुष्वास्स प्रोक्षतमस्तु प्रजापतिप्रियतां प्रियतां भगवान् प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु वावान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु वावान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु वावान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि ओं मता देवाः मन्त्रतः विष्णुचक्रमे पृथिव्याः सप्तधामिः इदं विष्णुचक्रमे त्रेधानि देवतं समूढमस्वागुंसरे त्रीणि पदावचक्रमे विष्णुर्गवादाभ्यः ततो धर्माणि धारयन्ने विष्णोः कर्माणि वसुदेतोः वृदानि वस्वसे इन्द्रस्य सखाः तद्विष्णोः परमं पदं सदा पश्यन्ति सूर्यः दिवीव चक्षुरा तदं तद्विप्रासो वन्यवोजार्ध्रवागं दत्सविन्दते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणसुस्तरस्य द्रविणोदा सरस्य प्रगिंसते द्रविणोदा वीरवतिषण्णो द्रविणोधारास्ते दीर्घमायुः यत्पुण्यं नक्षत्रं तत्पट्कर्वीतोपविशं यदा वै सूर्यविदेति अथ नक्षत्रं नैति यावत् सूर्यागच्छेति अत्यधिहन्यं पश्येति तावत् कुर्वीतत्कार्ये स्यात् पुण्याः यव कुरुते ओं भूः अद्य पूर्वोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिवेशनाः सर्वोत्तन्त्रविशुद्धत्वं शान्तत्वं स पुण्यावाचनं पुण्यां ब्रवन्तो अब्रवन्तु पुण्यां कर्मणोऽस्तु करुणा पुण्यां ब्रवन्तो अब्रवन्तु पुण्यां कर्मणोऽस्तु करुणा पुण्यां ब्रवन्तो अब्रवन्तु पुण्यां कर्मणोऽस्तु स्वस्तिरेन्द्रोद्धस्वासनः पूषाश्वेदाः स्वस्तिनस्तार्क्ष्वारिष्टनेमि स्वस्तिना बृहस्पतिर्ददातु ओं भूः अद्य पूर्वोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिवेशनाः सर्वोत्तन्त्रविशुद्धत्वं शान्तत्वं स पुण्यावाचर्मणि स्वस्तिं ब्रवन्तो अब्रवन्तु कर्मणे स्वस्ति कर्मण स्वस्तिं ब्रवन्तो अब्रवन्तु कर्मणे स्वस्ति कर्मण स्वस्तिं ब्रवन्तो अब्रवन्तु कर्मणे स्वस्ति श्रद्धास्मव्यनं सां सद्यां तिरन्देवमित्रधेयन्नोऽस्तु अनुराधान् हविषावर्धयन्तः शतञ्जीवं सदस्वीराः ओं भूवत्युपरोक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिवेशनाः सर्वोत्तन्त्रविशुद्धत्वं शान्तत्वं स पुण्यावाचर्मणि वृद्धिं ब्रवन्तो अब्रवन्तु कर्मवृद्धिदां कर्मवृद्धिं ब्रवन्तो अब्रवन्तु कर्मवृद्धिदां कर्मवृद्धिं ब्रवन्तो अब्रवन्तु कर्मवृद्धिदां वृद्धिः समृद्धिः पुण्याः समृद्धिः आबोहिष्टामयो भूस्थान ऊर्जेदादना महेरणाय चक्षे योपस्वतमार्दस्तस्य भार्यतेन उषतीरिव मात्रः तस्मारङ्गमावो शिक्ष्या जन्मधः आभोजनेधाजनः हिरण्यवर्णास्यः पावकायः जातः कस्य भोजाः सुन्दरः अग्नीया गर्भन्धद्रविरोपास्तान् आवसग्स्याना भवन्तु पवमानस्वर्जनः
पवित्रेण विदर्शिणिः यः पोता समनात्मा पुनन्तमादेव जनाः पुनन्तमनवोधिया पुनन्त विश्वायव जातवेदः पवित्रवते पवित्रेण पुनाहिमा शुक्रेण देवदिद्यते अग्ने कृत्वा कदगं रनु यत्ते पवित्रमक्षसि अग्ने वेतमन्तर ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्या गाहाति यस्यै बह्वीस्तर्वा विदवष्टाः ते आमनन्दसतमाज्येषु वयग्गुस्यां पतिहरीणां वैश्वानरोरश्मिर्माम्नातु वातः प्राणेन श्रमयभूः द्यावापदीपैसापयभिः श्रुतावरीयज्ञे मापनीतां बृहद्भिस्वितस्रुभिः वरिष्ठैर्देवनुभिः अग्ने दक्षैः पुनाहिमा येन देवा पुनता येनापो दिव्यङ्कसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संवृतकमृसं तस्मै सरस्ते दुहे क्षीरकं सत्परमदोदकं पावमानी स्वस्तेनीः सुतगाहि पयस्पतिः ऋषिभिः संवृतोऽर्थः ब्राह्मणे समृतं हितं येन देवाः पवित्रेण आत्मानं प्रदेशाः तेन सहस्रधारेण पावमान्यः पुनन्तमां प्राजापत्यं पवित्रं शतोद्यामुखं हिरण्मयं तेन ब्रह्म विदाभूयं पूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सहमापनातु सोमस्वस्त्यावरणसमीक्षाः यमो राजा प्रवणाभिः पुनात्मा जातवेदामोर्जयन्त्वापनातु तच्छयोरावृणीमहे गातं यज्ञाय गातं यज्ञवते दैवीः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः वोर्धञ्च गातभेषजं शन्नोऽस्तुद्यपतेः शञ्चतुष्पदे ॐ शान्तिः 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 प्राच्याहान्ति देवार्तिरामार्जयन्तां दक्षिणायान्ति स्मासाः पितरामार्जयन्तां प्रदेशान्ति सुगृहाः पशुवामार्जयन्तां उदेशान्तिशापोषदेव वनस्पतिमार्जयन्तां ऊर्ध्वायां यज्ञः संवत्सरो यज्ञवधर्मार्जयन्ताम् अथोधराधरैर्नागेभ्योमार्जयन्ताम् वास्तो आस्पदे प्रजानि हस्मान् स्वावेशानमिव भवानः इत्येमहे प्रजन्नो शश्वस्य दद्वदे शञ्चतुष्पदे वास्तोःस्पदे शक्मया संसदाते सक्षिमी श्रृण्या गातमत्याः आवक्षमतयज्ञेर्नो यूयं पातस्तस्तभिस्तानः अमीवः वास्तोःस्पदे विश्वारूपाण्याभिषन्ने सखास सेवयेदिनः अनोरणीयान् महतो महीयानात्मा गुहायां नीतोऽस्यन्तः तमः कृतं वसति वीतशोको धातः प्रसादान् महिमानमीशं सप्तः प्राणाः प्रभवन्ति सप्ताः सप्तार्च्य समिदः सप्तजिह्वाः सप्तैमे लोकाय चरन्ति प्राणा गुहास्यां निहिताः सप्त सप्त अतः समुद्रः गिरयत् सर्वे सान्दन्ते सिन्धव सर्वरूपाः वरुणान्मः सक्सेनान्मः पुनः पाद्याचं समर्पयामि वरुणान्मः सक्सेनान्मः दाभासा गुडभारं निवेदयामि ताम्बूलं समर्पयामि सुवर्णपुष्पक्षणां समर्पयामि शोभनार्थं क्षेमाय पुनरागमनाय च
ओं भूः अतिपुरोत्कृष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं प्रथरदेवतपजाञ्चकरिष्ये ओं शुचिवो हव्या षण्णो निसत्तां तपसोर्जत्तां स्वयं परिग्रीं तें दाय नागराजमावाहयामि सहस्रेशमावाहयामि शेषमावाहयामि अनन्तमावाहयामि प्रथरदेवताभ्यो नमः इदमासनम् इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदम् आचमनीयं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि हरिः ओम् स्वस्ति नः वेदामिष्णाभग स्वस्ति देवेदर्नरुणः स्वस्ति पूषां सर्वदातनः स्वस्ति द्यावाः पृथिवी सुचेतनाः स्वस्तेः वायुं बभ्रामहे सोमं स्वस्ति भुवनस्य स्पतिः बृहस्पतिं सर्वगणं स्वस्तेः स्वस्ते आदित्यासोः वोन्दनः विश्वेः देवानोः अद्य स्वस्तेः वैश्वानरोपसरग्निः स्वस्तेः देवाः वन्त्रिभुवः स्वस्तेः स्वस्ति नः रुद्रः पात्वमसः स्वस्ति मित्रावरुणः स्वस्ति वत्यरेवती स्वस्ति न इंद्रश्चाग्निश्च स्वस्ति नः इते कृधि स्वस्ति पन्था मनुचरेम सूर्या चन्द्रमसामिव पुनर्थताघ्नता जानता संगमेमहि स्वस्ते नन्तार्क्षमृष्टिनेमिं महद्धोतं वायसं देवतानाम् असुरघ्नमिन्द्रासकं समत्सु बृहद्यसो नाभं वारुहेम अम्हों चामाङ्गिरसञ्जयं च स्वस्त्यात्रेयं मनसा चताक्षं प्रेतपाणिशरणं प्रपद्ये स्वस्वं बाधे स्वयन्नोऽस्तु शुभगं शुभम् ृषेन्द्रः इदं विष्णुर्विचक्रमे त्रयधानदेवतं समूढमस्य वागुंसुरे विष्णुस्सर्वेषामधिपतिः परमः पुराणः परो लोकानामिदोदात्मन् भवते भवाय रक्षाबन्धनसमूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु
स्वस्तिदाभिषस्पदरुत्रः मतोऽसि ऋषेन्द्रः पुरेतनस्तस्तदा भयङ्करः श्रिये जातः श्रिय आनिर्याय श्रियम्बयो चरितृभ्यो दाति श्रियम्बसानामृतत्तमायन् भवन्ति सत्या समिधां दद्रौः श्रीदेव्यै नमः रक्षाबन्धनसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु स्वस्तिदाभिषस्पतिरुत्रः मृतोऽसि ऋषेन्द्रः पुरेतनस्तस्तदा भयङ्करः स्वस्तिदाभिषस्पतिरुत्रः मृतोऽसि ऋषेन्द्रः पुरेतनस्तस्तदा भयङ्करः मेदिनी देवी वसुन्धरा स्यात् सदा देवी वासवीः ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः भूदेव्यै नमः रक्षाबन्धनसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु स्वस्तिदाभिषस्पतिरुत्रः मृतोऽसि ऋषेन्द्रः पुरेतनस्तस्तदा भयङ्करः विष्णुर्मां रक्षतु चक्रदोर्ध्वन्दनः पूर्वकं शक्तिर्दक्षिणपुरङ्गदोदितीर्नन्दगोदस्तात् वासिकिरन्तरे स्थिरेस्त्राः विघ्ना ईशा प्रसादादिन्द्राभयात् दुःखात् यमो वरुणो विक्रमात् कुबेरो तक्षार्थीः सर्वाभ्यो गुणाभ्यः सम्यक् मनसा सर्वे रक्षन्तु नमो वेङ्कटेशाय नमो स्वामिनः वैवाहिकोत्सकर्माङ्गम् आघारहोमकर्म ऋषि ओं यतोन्विन्द्रं स्तवाहां शुद्धं शुद्धेन साम्नाः शुद्धैरुक्तैर्वाहार्धांशं शुद्धाकिर्वाहान् देवाद्रवणमाजन्ता मय्या शिरस्तमय देवहूति नमो वेङ्कटेशाय नमो वेङ्कटेशाय अग्निमश्वत्थाधव्यवागं समीगर्भाजनन्व्योमि अभूः स्वा देवप्रसवा ब्रह्मज्ञानं ब्रह्मसाधिमस्त्र वेनाभः सबुद्ध्यापमासविष्टाश्चोन्मतशिव ब्रह्माणमावाहयामि प्रजातिमावाहयामि पितामहमावाहयामि हिरण्यर्भावाहयामि ब्रह्मस्येदमासनं सोमो धेनुकं सोमोर्वन्तमास सोमो वीरं कर्मणिं दातु साधन्यं तिकं सभयं पितृश्रवणं यदा तस्मै सोमावाहयामि ज्ञानमावाहयामि इन्द्रमावाहयामि चन्द्रमावाहयामि सोमस्येदमासनं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवता देवतनागस्तुष्टेजमानोऽस्तु अप्तर्हीनागं सुधा मित्रलगस्तत्रेवं यज्ञं यजमानशदेहि ओम प्रोक्ष सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवता देवतनागस्तुष्टेजमानोऽस्तु अप्तर्हीनागं सुधा मित्रलगस्तत्रेवं यज्ञं यजमानशदेहि ओम प्रोक्ष पवित्रेः स्तो वैष्णव्येस्तो यज्ञेः स्तो वायुभूतेस्तो विष्णुर्मनसा भूतेस्तो यज्ञसभावनेस्थः परसरसपवित्रेः स्तो वैष्णव्यो देवसवितप्रसपनात् त्वच्छिद्रेण पवित्रेण वसोस्वरस्मिराभो देवीरग्रे भुवोग्रे भुवोग्रिं यज्ञं नेताग्रे यज्ञपतिं दत्त युष्माणीन्द्रौनितूर्ययुजमिन्द्रनिध्वं तूर्ये प्रोक्षदास्ता विष्णवे नमः विष्णोस्तुपोऽसि दक्षिणता विष्णोस्तुपोऽसि देवेभ्यः विष्णोस्तुपोऽसि श्रुतासि घृतासि ध्रुवासि तारणासि वानस्पत्यो देवेभ्यः सन्दस्व ब्रह्मण्णवः प्रणेष्यामि यजमानमातुं इच्छा प्रणयज्ञं देवतावर्धयत्तन्नागस्य यजमानोऽस्तु सप्तर्षीणागं सदा मित्रलोकस्तत्रेवं यज्ञं यजमान वेङ्कटेशाय
शान्तमनवाजपेय पौण्डरीकाश्वमेधादि शतकृत पुण्यफलावाप्त्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्या सारूप्या सामीप्या सायुज्य चतुर्विधमोक्षफलसिद्ध्यर्थं परव्यूह अन्तर्यामि अर्चावतारस्वरूपृण्वैः भृग्वादिभिर्मन्वादिभिर्दिव्यवशिष्टायुक्तगृह कन्यादानकल्पोक्त कन्यादानमहादानं करिष्ये। अस्य श्रीमदादि नारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याण गुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रगदापद्माङ्कित कोटिसूर्यप्रकाशकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस आगमोक्तप्रकारेण आङ्गिरथ बारहस्पत्य भारद्वाज त्रयार्षयप्ररान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह अन्तर्यामि अर्चावताररूपस्य श्रीमहाविष्णोः परब्रह्मणो नप्त्रे आङ्गिरथ बारहस्पत्य भारद्वाज त्रयार्षयप्ररान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्तिस्थितिलयकारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गिरथ बारहस्पत्य भारद्वाज त्रयार्षयप्ररान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवतागण निकुट मकुट मणिगण विजृम्भित पादारविन्दस्य श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राय आङ्गिरथ बारहस्पत्य भारद्वाज त्रयार्षयप्ररान्वित भारद्वाज गोत्रोद्भवाय भक्तलोकपरिपालनाय किरीटाहार केयूर दिव्याभरणभूषिताय कौस्तुभालङ्कृताय दिव्यपीताम्बरधराय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्य दिव्याद्भुत नित्ययौवन स्वभावलावण्य तेजोरत्नाकराय अखिल शाखाध्यायिनो श्रवणनक्षत्रे मकररासु जाताय श्री श्रीनिवासस्वामी परब्रह्मणे वराय ऋग्यजुस्सामधर्वण सकलवेदाध्यायिनीं भार्गवच्यवनाप्नुवान् आर्ववैदुलपञ्चार्षेप्ररान्वित भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं स्वराङ्गना संसेवित पादारविन्दां श्रीमहाविष्णोः वक्षस्थलनिवासिनीं अनन्तगुणात्मिकां भृगोसङ्कल्पतनयां भार्गवीं उत्तरफल्गुनीनक्षत्रे कन्यारासु जातायां श्री श्रीदेवी नाम्नीं इमां कन्यां वृणीद्वमे दास्यामि। ऋग्यजुस्सामधर्वण सकलवेदाध्यायिनीं काश्यपावत्सारणे ध्रुवत्रयार्षेप्ररान्वित काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सुराङ्गना संसेवित पादारविन्दां श्रीमहाविष्णोः अत्यन्तमनोहरीं कश्यपप्रजापतेः सङ्कल्पतनयां काश्यपीं रेवतीनक्षत्रे मीनरासु जातायां श्रीभूदेवी नाम्नीं इमां कन्यां वृणीद्वमे दास्यामि। कन्यां कनकसम्पन्नां कनकाभरणैरुदां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकं जिगीर्ष्या सालङ्कृतां मां साध्वीं सुशीलाय सुमेधसे प्रेतोऽहं प्रेक्षामि सर्वकाम्यार्थसिद्धये विश्वम्भरा विश्वरूपा सद्गुण्य सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु। प्रजापतिस्तोमगं राजानुमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुताम् अथ सीता सावित्री सुमङ्गलीर्यं मधोरिमां समेधवस्यत सौभाग्यमत्वै तत्त्वायादास्तं विपरेतन श्रिये जातश्रिय आनिर्याय श्रियम्बजोचरदिभ्यो दाति श्रियम्बसानामृतत्तमायन् भवन्ति सत्या समिधां तद्रौः श्रीदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु। प्रजापतिस्त्वमुखं राजानुमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथा सीता सावित्री
सुमङ्गलीर्यं मधुरिमागुं समेधवस्यता सौभाग्यमत्वे दत्त्वायादास्तं विपरेतना मेदिनी देवी वसुन्धरा स्यात् सदा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मणः भूदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं प्रधानहं होष्ये तेर्मण्यस्वा सरस्तेर्मण्यस्वा देवे तप्रथवा अग्ने तप्रथमो देवतानागं सोहस्य प्रजां चतुमतिभाषात् तदेकं राजावरुणमनितां धेगुस्त्रीपत्रमः नरोधा स्वाहा मम्मे वर्णस्य हेमद्वाचमुड्या त्वां वस्त्राचके स्वाहा तत्त्वायां ब्रह्मणा वन्दमानस्दाशाः तेजमानो विर्भिः अहेडमानो वर्णेः बौद्धर्षिं समान आयुः प्रमोषि स्वाहा तन्नाग्नेवर्णस्य विद्वान् देवस्येडभयासिष्ठाः यजुष्ठो वनितमस्वहिषाणो विश्वाद्वेषागं च प्रमुत्य स्वाहा तन्नोऽग्नेयमो भवति नेतुस्वास्यावसोऽवजिष्ठौ अवयक्षणवर्णमृणानुभिः मृडीगं सहो नियधि स्वाहा तमग्ने अयास्यासन्मनसायितः अयासन् हव्यमूषेयानो देहि वै जग्गु स्वाहा ॐ भूस्वाहा ॐ भूस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वस्वाहा ऐते नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः द्विधतप्रासावीः ॐ भूतिभुरोक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमं होष्ये ऐतेन मनस्वा नूतेन मनस्वा सरस्तेन मनस्वा देवतप्रसवा इमां लाजान्तराज्यमभिकार्याम् इमां लाजानापामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्यबब्रूते अग्नौ लाजानावन्ति दीर्घायुरस्तरेपतिरेदन्तां ज्ञातयो मम स्वाहा उदायुसा स्वायुषोदो हि देनागमृतेनोत्पद्यन्यस्य सुष्मेण दस्तामृतागम् अनु विश्वावदत्त्वया वयं धारावदन्या इव अतिगाहे महिद्विषः इमां लाजानापामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्यबब्रूते अग्नौ लाजानावन्ति दीर्घायुरस्तरेपतिरेदन्तां ज्ञातयो मम स्वाहा उदायुसा स्वायुषोदो हि देनागमृतेनोत्पद्यन्यस्य सुष्मेण तस्थामृतागम् अनु विश्वावदत्त्वया भुजं धारावदन्या इव अतिगाहे महिद्विषः इमां लाजानापामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्यबब्रूते अग्नौ लाजानावन्ति दीर्घायुरस्तरेपतिरेदन्तां ज्ञातयो मम स्वाहा उदायुसा स्वायुषोदो हि देनागमृतेनोत्पद्यन्यस्य सुष्मेणोदस्थामृतागम् अनु विश्वावदत्त्वया भुजं धारावदन्या इव अतिगाहे महिद्विषः ॐ भूस्वाहा ॐ भूस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वस्वाहा तेन मुखस्थाः तेन मुखस्थाः सरस्तेन मुखस्थाः देवतः प्रासावीः ॐ भूतिभुरोक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्वरमन्त्रपर्यातनात् प्रास्तात्मतो दिवैष्णुं होष्ये एतेन मनस्वा अनुमतेन मनस्वा सरस्तेन मनस्वा देवतप्रसवा ॐ मतो देवाहुन्द्रतो विष्णुचक्रमे दिव्या श्रद्धां विस्वाहा इदं विष्णुचक्रमे त्रयधानि देवतं समोढमस्वागं श्रेय स्वाहा त्रीणि पदावचक्रमे विष्णुगोपादाभ्यासधर्मान् धारयन् स्वाहा विष्णोः कर्मानुस्थितोः वृतानुस्सेन्द्रसेजसगा स्वाहा तद्विष्णोः परमं पदं सदा प्रसन्सूर्यः दिव्यचक्षादग् स्वाहा तद्यप्रासो पुण्यवोजार्ध्रवागं तत्सविन्दते विष्णोद्यत्रं पदग् स्वाहा ॐ भूस्वाहा ॐ भूस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वस्वाहा एतेन मुखस्थाः नुतेन मुखस्थाः सरस्तेन मुखस्थाः देवतप्रासावीः ॐ भूतिभुरोक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं कर्मसाफलतं परिष्टातन्त्रं करिष्ये ऐतेन मनसा नुतेन मनसा सरस्तेन मनस्वा देवतप्सवा यदस्य कर्मणोतीतं विद्यानं निहाग्रम् अग्निस्वष्टा कृतं कृतवत् स्वाहा अग्नेः ष्टगते सुतावतातेनां कामानागसमुद्रित्रे स्वाहा अग्ने स्वाहा अग्ने नदाय स्वाहा अग्ने नपते स्वाहा
प्रजापते स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यो स्वाहा सर्वाभ्यो देवताभ्यो स्वाहा सर्वत्रिवादिष्टं सर्वत्रिवाणाष्टं देवतमस्मै स्वाहा अग्ने सृष्टगते स्वाहा वास्तुपते नमो वास्तुपते स्वाहा जन्मात्मनम् इन्द्राभूदग्निस्तत्पुनरः जातवेदावशिष्ये स्वाहा पुनरग्निचक्षुरात्मनिन्द्र बृहस्पति पुनर्मेश्वराज्वं जिक्षात्मक्षो स्वाहा इष्टेभ्य स्वाहा वसिष्ठेभ्य स्वाहा भेषन्दृष्टे स्वाहा निष्कृत्यै स्वाहा द्योराध्यै स्वाहा देवेभ्य स्वाहा तनूभ्य स्वाहा वृद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा आश्रावितमत्याश्रावितं षट्कुलमत्योक्तं च यज्ञे अतिरिक्तं कर्मणो यच्छेन्नमग्नपर्वाणि प्रज्ञेतकल्पेन स्वाहा कदाचिद्यमान् स्वाहा यत्र मत्वान्तर्गां किञ्चस्मिन् यज्ञे मन्ततः कर्मतो वा अने आहुत्यात् समयां शृण्वन्तर्पयन् देवा अवजन्तां विदेन स्वाहा स्वस्ति नेन्द्रोर्धस्वास्तनः पूषा श्वेदाः स्वस्ति नस्ताक्षरिष्णेमि स्वस्ति न बृहस्पति ददातु स्वाहा समितस्तेजोस्तेजोमय देहि स्वाहा यमसधि मुक्त्योर्मे बाहि स्वाहा सूर्यसधि में चक्षुर में बाहि स्वाहा सोमसधि में चित्तम में बाहि स्वाहा वायोर्धि में प्राणान में बाहि स्वाहा ब्रह्मणाधि में बुद्धि में बाहि स्वाहा सप्तते अग्नि समित सप्तेवा सप्तश सप्ताम प्रियाणि सप्तहोत्रा सप्तात्वान्ति सप्तयो निरावरण स्वागतेन स्वाहा अग्निर्भुक्तं वेदिर्भुक्तं देवर्भुक्तं पृथिवीभुक्तं वोषधवनस्पतिं दर्वाशस्य भुक्तं अग्निर्जीर्णं वेदजीर्णं द्योर्जीर्णं पृथिवीजीर्णं वोषधवनस्पतिं दर्वाशस्य जीर्णं स्वाहा सप्तते अग्ने समित सप्तवा सप्तश सप्ताम प्रियाणि सप्तहोत्राः सप्तधात्वान्ति सप्तयो निरावरण स्वागतेन स्वाहा प्रददान विद्वानुष्टब्देन पूर्णमाहुतिं च मनसा प्रजापते स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो देवस्त्रिपदो पृथिवीस्त्रिपदो ब्रह्माद्यास्त्रिप्यन्तां वोषधो वनस्पतिगन्धर्वासर्जत्रिप्यन्तां यदक्षप्रदामः प्रविदामः साक्ष्यमस्तत्रिप्यन्ताम् एतेनमग्रस्ताः सरस्तेनमग्रस्ताः देवतप्रासाभिः पवित्रमसि पवित्रं मे भूया स्वाहा पूर्णमसि पूर्णं मे भूया स्वाहा मे चेष्टा राज्याः दक्षिणतः विष्णोः सर्वमसि पश्चिमतः विष्णोः सर्वमसि प्राच्यां विष्णोः सर्वमसि सर्वान् समूह्य ग्रन्थिं विसृज्य अद्भिः प्रोक्ष आप्यायन्त्वामिति जुहोति आप्यायन्त्वामा भवोषधयो मृदां प्रषदय सिद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यं सर्वयज्ञकृतं भवेत् अग्निमारुतयोद्भूतिः आदित्य सोमो नमः त्र्यायुषं जमदग्नेः कश्यपस्त्र्यायुषं तद्देवानां त्र्यायुषं कन्यास्त्र्यायुषं दीर्घायुत्वाज बलाज शताज शतं च वर्षे त्र्यायुषं दीर्घायुत्वाज बलाज शताज शतं च वर्षे त्र्यायुषं दीर्घायुत्वाजा बलाजा शताजा सञ्चवर्षेत्र्यायुषम् आपोहिष्टामयो भोस्तानम् ऊर्जेदादना महेरणाय चक्षे योपस्वतमार्दस्तस्य वार्यतेन उषतीरिव मात्रः तस्माहरङ्गमापो सक्ष्याय जन्मथा आपो जनेधाजनः यत्तेऽग्ने तेजस्विनाहं तेजस्वी भूजा समृत्तेऽग्ने वर्चस्विनाहम्